कृष्णं वन्दे जगद्गुरुम्। अस्यां व्याकरणकक्षायां भवतीनां समीक्षां स्वागतम्। अद्य वयं सूत्रार्थ कथन प्रक्रमे द्वितीयदिने समुपस्थिताः स्मः। अद्य आरभ्य सर्वेषां यथावत् सूत्रकथनं, वृत्तिकथनम्, अर्थकथनम्, आवश्यकतायां सत्यां हिन्द्यार्थकथनम् इति क्रमेण अस्माकं सर्वेपि प्रतिभागिनः करिष्यन्ति। किन्तु अद्य आरभ्य अस्माकं गदाधर महोदयः एतद् निर्वहति कक्षां। तो अहं गदाधर महोदयं निवेदयामि कक्षायाः निर्वहणं करोतु। गदाधर जी। ओम श्री गुरुभ्यो नमः। ओम श्री गणेशाय नमः। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीय प्रवेशाय लघुसिद्धान्तकौमुदीम् अस्मिन् सूत्रवृत्त्यर्थकथनकक्षायां भवतां समेषां स्वागतमस्ति। गतदिवसे अपि अस्माकं वयं पञ्च सहपाठिनः पञ्चशः सूत्राणां वृत्त्यर्थकथनं कृतवन्तः। अद्यापि एकैकशः पञ्चशः सूत्राणां वृत्त्यर्थकथनं करिष्यन्ति। तर्हि सर्वप्रथमम् अहं निवेदयामि, संध्या भगिनी निवेदयामि, सा पञ्चानां सूत्राणां वृत्त्यर्थकथनं करोतु इति। संध्या भगिनी। आम्, धन्यवाद महोदय। नमो नमः आचार्याभ्यो, नमो नमः सर्वेभ्यः सर्वाभ्यश्च। अद्य अहं प्रथममेव सूत्राणां स्पष्टीकरणस्य प्रयत्नं करोमि। तर्हि दोषाः भविष्यन्ति चेत् तेषां परिहारार्थं साहाय्यं कुर्वन्तु कृपया। मम प्रथमं सूत्रमस्ति अन्तादिवच्च। षष्ठम अध्यायस्य प्रथमपादस्य 85 सूत्रमस्ति एतत्। एतत् सूत्रं लघुकौमुद्याम् ओमाङ्गोश्च इति सूत्रानन्तरं दत्तमस्ति। ओमाङ्गोश्च इति सूत्रे दत्तम् उदाहरणमस्ति शिव अधिकम् आङ् अधिकम् इहि। अत्र आङ् इति उपसर्गवाचकः शब्दः। अत्र शिव अधिकम् आङ् अधिकम् इहि इति परिस्थित्यां शिव तथा आङ् इत्यत्र दीर्घसन्धिः भवति, तथा आङ् अधिकम् इहि इत्यत्र ङकारस्य लोपस्य पश्चात् आ अधिकम् इहि इति गुणसन्धिः अपि प्राप्ता। अत्र प्रश्नम् उत्पन्नं जातं, दीर्घसन्धिः प्रथमः करणीय अथवा गुणसन्धिः। तर्हि अत्र असिद्धं बहिरंग अंतरंगे इति परिभाषा साहाय्यार्थम् आयाति। एतया परिभाषया एतत् स्पष्टं जातं यत् यत्र अंतरंगं बहिरंगं च कार्यं युगपत् प्राप्यते तदा बहिरंगं कार्यम् असिद्धं मत्वा अंतरंगं कार्यं प्राधान्येन करणीयम्। अतः शिव अधिकम् एहि इति रूपं प्राप्तम्। किन्तु अत्र पररूपं कर्तुम् आङ् इति पदं न दृश्यते। अतः एहि इति धातुरूपे आङ्त्वम् आनेतुम् एकम् अतिदेशसूत्रं प्रवर्तते। अत्र वयं सर्वे तु जानीमः एव यत् अतिदेशसूत्रं नाम यत्किमपि इष्टकार्यार्थम् आवश्यकम् अस्ति तद् यदि उपलब्धं नास्ति चेत् सूत्रस्य आधारेण तत् लभनीयम् एव। सूत्रमस्ति अन्तादिवच्च सूत्रवृत्तिः। यः अयम् एकादेशः सः पूर्वस्य अन्तवत् परस्य आदिवत् स्यात्। अर्थात् ओमाङ्गोश्च इति सूत्रेण पूर्वपरयोः स्थाने यः एकः पररूपः कथितः सः कर्तुं शिव अधिकम् एहि अस्मिन् उदाहरणे एहि इति पदे आङ्त्वम् आनेतुम् अन्तादिवच्च इति सूत्रम् उपयुक्तम् अस्ति। वस्तुतः अत्र द्वे कार्ये प्रवर्तते। एहि इत्यत्र आङ्त्वं तथा ईत्वं, परन्तु इष्टरूपं साधयितुं वयम् आङ्त्वं स्वीकुर्मः। अनेन प्रकारेण वयं शिव अधिकम् एहि मध्ये
आं त्वम् आनीय कार्यपश्चात् शिवेहि इति इष्टं रूपं प्राप्तम्। मम अग्रिमं सूत्रमस्ति अकस्सवर्णे दीर्घः। अत्र अकः पंचमी एकवचनं, सवर्णे सप्तमी एकवचनं, दीर्घः प्रथमा एकवचनं रूपमस्ति। इको यणचि सूत्रात् अचि इति रूपं इति पदम् आयाति। एकः पूर्वपरयोः इति अधिकारसूत्रात् एकः तथा पूर्वपरयोः द्वे अपि पदे आयाति। अस्य वृत्तिः अस्ति अकस्सवर्णे अचि परे पूर्वपरयोः दीर्घः एकादेशः जातः। अर्थात् अक् इति प्रत्याहारे अ इ ऋ ऋ अ इ उ ऋ ऋ एते वर्णाः वर्तन्ते। अच् इति प्रत्याहारे अ इ उ ऋ ऋ ए ओ ऐ औ एते वर्णाः वर्तन्ते। अतः अप्रत्याहारस्थवर्णात् यः सवर्णः अच् यदा परे भवति तर्हि द्वयोः स्थाने एकः दीर्घादेशः भवति। किन्तु अप्रत्याहारे तथा अच् प्रत्याहारे च वर्णाः समानाः नास्ति। नाम अच् प्रत्याहारे अधिकाः वर्णाः सन्ति, किन्तु सूत्रार्थे सवर्णानाम् अपेक्षा वर्तते। अतः तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रेण उच्चारणस्थानं तथा प्रयत्नं मेलयित्वा सवर्णानां ग्रहणं करणीयम्। तस्य फलरूपेण एव अकारस्य अकारेण एव सवर्ण संज्ञा क्रियते। उकारस्य उकारेण एव सवर्ण संज्ञा क्रियते। एवमेव अ इ उ ऋ एतेषां सवर्ण संज्ञा जाता। ऋ इत्यस्य ग्रहणं न भवेत्, यतः तस्य दीर्घरूपं नास्ति। किन्तु यदि भवेत् तर्हि दीर्घ ऋकारस्य ग्रहणं जातम्। उदाहरणानि: दैत्य अधिकम् अरि। अत्र दैत्य इति शब्दस्य अन्त अक्षरम् अस्ति अ, अरि इत्यत्र आदिवर्ण अस्ति अ, तर्हि रूपं भवेत्, सन्धि भवेत् दैत्यारि। तथैव उदाहरणमस्ति श्रीशः, इकारस्य उदाहरणम्। उकारस्य उदाहरणमस्ति विष्णुदयः, तथा ऋकारस्य उदाहरणमस्ति होतृकारः। अत्र अणुदित् सवर्णस्य चा प्रत्ययः इति सूत्रेण आ इ उ ऋ एतेषां वर्णानाम् अपि ग्रहणं भवति। यद्यपि अविधीयमान सवर्णानां ग्रहणं भवति तर्हि तेषाम् अपि दीर्घादेशः एव भवति। अच् प्रत्याहारे ए ओ ऐ औ एते वर्णाः आयान्ति। तस्य प्रयत्नं तु विवृतमस्ति, किन्तु उच्चारणस्थानं समानं नास्ति। एतत् सूत्रम् अकस्सवर्णे दीर्घः, एतत् सूत्रम् आद्गुणः तथा इको यणचि इति सूत्रयोः अपवादः भवति। मम तृतीयं सूत्रमस्ति एङ् पदान्तादति। अत्र एङ्गः पदान्तात् तथा अति इति पदानि वर्तन्ते। पश्चात् एकः पूर्वपरयोः इति अधिकारसूत्रात् एकः तथा पूर्वपरयोः इति द्वे पदे आयान्ति। तथा पूर्वः इति शब्द अमिपूर्वः इति सूत्रात् आयाति। अर्थात् पदान्तात् एङ्गः अतिपरे पूर्वपरयोः स्थाने पूर्वरूपम् एकादेशः भवति। उदाहरणमस्ति संबोधनस्य हे हरे अधिकम् अव इति परिस्थित्यां संधि भवति हरेव अथवा हरेव। अत्र हरेव नाम अकारस्य स्थाने अवग्रह आयाति। तत् अवग्रहं पूर्वरूपं संधि निर्दिश्यति। एतद् रूपं हरेव इति अपि लेखितुं शक्यते, तथा हरेव अत्र अकार अवग्रहरूपेण उपस्थितः अस्ति। एतत् अवग्रहरूपं पूर्वरूपं दर्शयति। तथैव द्वितीयम् उदाहरणमस्ति विष्णो अधिकम् अव। अत्र अपि द्वे रूपे भवता विष्णोव
विष्णोव। अग्रिमं सूत्रमस्ति सर्वत्र विभाषा गोः। वयं सर्वे जानीमः विभाषा नाम विकल्प। एतत् एङ्गन्त गो शब्दस्य प्रकृतिभाव विधायकं सूत्रमस्ति। वृत्तिः लोके वेदे च एङ्गन्तस्य गोः इति वा प्रकृतिभावः पदान्ते गो अग्रम्। अत्र एङ् पदान्तादति सूत्रात् पदान्तात् इति शब्दमायाति, किन्तु विभक्ति विपरिणामेन पदान्तस्य इति षष्ठ्यन्तं रूपं गृह्यते। अर्थात् पदान्तस्य गो शब्दस्य विकल्पेन सर्वत्र कार्यं भवति, नाम वेदे अपि लोके अपि। अत्र प्रकृत्यान्तः पादमव्ययपरे इति सूत्रात् प्रकृत्या इति पदम् अनुवर्तते। एतेन सूत्रेण प्रकृतिभावः भवति। एतत् प्रकृत्या पदम् आदेशबोधकम् अस्ति। पदान्तात् तर्हि पदान्तात् एङ्गः गोः अतिपरे प्रकृतिभावः भवति। नाम गो शब्दः एङ्गन्तः अपि भवतु पदान्तः अपि अस्तु, तर्हि तदा एव प्रकृतिभावः भवति। उदाहरणं गो अधिकम् अग्रम्। अत्र गो शब्द एङ्गन्त अस्ति, पदान्त ओकारः अस्ति, तर्हि गो अग्रम् इति प्रकृतिभावरूपं भवति। एकं रूपं पूर्वरूपम् अपि भवति। एङ्गः पदान्तादति इति सूत्रस्य सहाय्येन तद्रूपं गोग्रम्। अत्र अपि अकारः अवग्रहरूपेण उपस्थितः अस्ति। अत्र वृत्तौ एकः अंशः आयाति। एङ्गन्तस्य किं? तर्हि तस्य अर्थः अस्ति ओदन्त गो शब्दस्य एव प्रकृतिभाव संधि विकल्पेन भवति, किन्तु उकारान्त गो शब्दस्य न भवति। तर्हि गो शब्दः तु ओकारान्तः अस्ति, उकारान्त तु नास्ति एव। अतः अत्र उदाहरणमस्ति चित्रगु अधिकम् अग्रम्। अत्र पदान्ते उकारः दृश्यते। अत्र चित्रगु इति समासपदमस्ति। अत्र समासे उकारः दृश्यते, किन्तु पदान्ते ओकारः वर्तते। अतः अत्र प्रकृतिभावः न करणीयः। अतः चित्रगु अधिकम् अग्रम् अत्र इको यणचि सूत्रेण चित्रग्वग्रम् इति रूपं प्राप्तम्। अग्रे वृत्तौ लिखितमस्ति पदान्ते किं? गोः। अत्र गो शब्दस्य पदान्तात् प्रकृतिभावः भवति इति उक्तम्। अर्थात् यदा शब्दः अपदान्तः अस्ति चेत् प्रकृतिभावः न भवेत्। उदाहरणार्थं गो अधिकं गसि अथवा गस् इति प्रत्यये परे केवलं गो शब्दस्य पदसंज्ञा नास्ति, यतः तत् सुबन्तं नास्ति। अतः सर्वत्र विभाषा गोः इति सूत्रस्य प्रवृत्तिः एव न भवति। अतः गसि गसोश्च इति सूत्रेण गोः इति पंचम्यन्तं तथा षष्ठ्यन्तं च रूपं प्राप्तम्। अधुना प्रकृतिभावस्य अभावात् अवङ्गस्फोटायनस्य इति सूत्रस्य प्रवृत्तीकरणाय अग्रिमं सूत्रम् एतत् परिभाषासूत्रमस्ति अनेकाल्चित् सर्वस्य। अत्र मूलतः वृत्तिः न दीयते, किन्तु ग्रन्थकारेण लिखितमस्ति अनेकाल् यः आदेशः षित् च सः सर्वस्य षष्ठी निर्दिष्टस्य स्थाने स्यात्। सामान्यार्थेन यः आदेशः अनेकाल् युक्तः अस्ति, नाम यत्र आदेशे अनेकाः वर्णाः सन्ति तथैव यत्र आदेशस्य शकारः इत् संज्ञकः अस्ति, सः आदेशः सम्पूर्णस्य षष्ठी निर्दिष्टस्य स्थाने भवति। एतत् परिभाषासूत्रम् अलोन्त्यस्य इति परिभाषासूत्रस्य अपवादसूत्रमस्ति। अर्थात् अलोन्त्यस्य सूत्रं केवलम् अन्त्यहलः स्थाने आदेशं करोति, उत अनेकाल्षित् सर्वस्य परिभाषा सम्पूर्णस्य स्थाने आदेशस्य सहाय्येन परिवर्तनं करोति। उदाहरणार्थं राम अधिकं भिस् इति प्रयोगे अतो भिस् ऐस् इति सूत्रेण भिस् इत्यत्र ऐस् आदेशः क्रियते। अत्र अनेकाल्षित् सर्वस्य इति सूत्रेण
स्थाने भिस् यः अनेकाल् अस्ति तत्र ऐस् इति आदेशः भवति। अनेन प्रकारेण मया यथामति स्पष्टीकरणं दत्तं। सर्वेभ्यः बहवः धन्यवादाः। नमो नमः। धन्यवादाः। भगिनी बहुशः धन्यवादाः। अधुना अस्माकं कक्षायाः सहपाठिन्यै दया भगिनी निवेदयामि, सा अपि पञ्चानां सूत्राणां वृत्त्यर्थौ उपस्थापयतु इति। दया भगिनी। आं धन्यवादः महोदय। सर्वेभ्यो नमो नमः। मम गुरुभ्यो नमो नमः। यानि पञ्चसूत्राणि मया पठितानि तत् प्रथमं सूत्रमस्ति ङिच्। सूत्रे अस्मिन् पदद्वयं ङित् प्रथमा एकवचनान्तं पदं च अव्ययपदम्। अलोन्तस्य परिभाषा सूत्रस्य अनुवृत्तिः अत्र भवति। सूत्रस्य वृत्तिः गिदनेकालप्यन्तस्यैव स्यात्। सूत्रस्य अर्थः अपि एवं प्रकारेण भवति। गित् अनेकाल् अपि अन्तस्य एव स्यात्। अस्माभिः पूर्वं पठितं यदा आदेशः अनेकाल् भवति तदा सम्पूर्णस्य स्थाने भवति। अनेकाल्शित् सर्वस्य परिभाषया संध्या भगिनी अधुना एव उक्तवती अनेकाल्शित् सर्वस्य इति परिभाषासूत्रं। तर्हि सम्पूर्णस्य स्थाने भवति, परन्तु अत्र अवङ् आदेशः यः भवति सः अनेकाल् अस्ति, तर्हि केवलम् अन्तिमस्य अलस्य स्थाने एव भविष्यति। अस्माभिः अजन्तपुल्लिङ्गप्रकरणे पठितं सखी शब्दः। सखी शब्दे अनङ् आदेशः भवति अनङ्गसौ इति सूत्रेण। तर्हि सः आदेशः ङित् अस्ति, अतः सम्पूर्णस्य सखी शब्दस्य स्थाने न भविष्यति। तर्हि केवलं सखी इत्यत्र यः इकारः वर्तते अन्तिमस्य इकारस्य स्थाने एव भविष्यति। द्वितीयं सूत्रमस्ति अवङ् स्फोटायनस्य। सूत्रे अस्मिन् पदद्वयम् अवङ् इति प्रथमा एकवचनान्तं पदं, स्फोटायनस्य इति षष्ठी एकवचनान्तं पदम्। अत्र सूत्रत्रयात् पदचतुष्टयम् अनुवर्तन्ते। एङ्गः पदान्तादति इत्यतः एङ्गः पदान्तात् सर्वत्र विभाषा गोः इति सूत्रात् विभाषा गो इको यणचि अत्र अचि इति पदम्। सूत्रस्य वृत्तिः पदान्ते एङ्गन्तस्य गोरवं वाचि गवाग्रं गोग्रं पदान्ते किं गवि। सूत्रार्थः अचिपरे एङ्गन्तस्य पदान्ते गोः विकल्पेन अवङ् आदेशः भवति। पदान्तस्य गो शब्दस्य अवङ् आदेशः भवति। अत्र अवङ् आदेशः ङित् अस्ति, तर्हि अन्तिमस्य अलस्य स्थाने एव भविष्यति। अत्र उदाहरणं दीयते गो अग्रम्। हलन्त्यं तस्य लोपः इत्यनेन गकारलोपः भविष्यति। अकस्सवर्णे दीर्घः इत्यनेन सन्धिं कृत्वा गवाग्रम् इति रूपं निष्पाद्यते। अत्र यत्र अवङ् आदेशः न भविष्यति तत्र एङ् पदान्तादति इति सूत्रेण गोग्रं तथा च सर्वत्र विभाषा गोः इत्यनेन गो अग्रम् इति रूपद्वयम् अस्माभिः पठितं। सूत्रार्थः यदस्ति अचिपरे एङ्गन्तस्य पदान्ते गोः विकल्पेन अवङ् आदेशः भवति। अत्र पदान्ते किमर्थम् उक्तं, तस्य प्रत्युदाहरणम् अत्र दत्तमस्ति। प्रत्युदाहरणम् इति उच्यते गो अधिकं गि। गि इति सप्तमी एकवचनान्तं सुप्रत्ययः अस्ति। अत्र गो शब्दः पदान्तः नास्ति, अत्र पदकार्यं जायमानमस्ति, अतः गो शब्दे अवङ् आदेशः न भविष्यति। तर्हि सामान्यतया एचो यवायावः सूत्रेण यत् अवादेशः भवति तद् अत्र एचो यवायावः सूत्रेण कार्यं भविष्यति। तर्हि गो अधिकं गि अत्र गकारलोपः भविष्यति, इ अवशिष्यते। गो शब्द एङ्गन्तः अस्ति, किन्तु अत्र पदान्तः नास्ति इति तु मया पूर्वकथितमेव। अतः तत्र एचो यवायावः इत्यनेन अयादिसन्धिः भविष्यति। तर्हि ग अव इ अत्र सन्धिकार्यं क्रियते चेत् गवि इति रूपं निष्पाद्यते। मम तृतीयं सूत्रमस्ति इन्द्रे च।
सूत्रे अस्मिन् सूत्रे अपि पदद्वयम् इन्द्रे सप्तमी एकवचनान्तं पदं च इति अव्ययपदम् अत्रापि सूत्रत्रयात् पदत्रयस्य अनुवृत्तिः पद त्रिपदानि अनुवर्तन्ते एङ्गः पदान्तादति इति सूत्रात् एङ्गः सर्वत्र विभाषा गोः सूत्रात् गोः इति पदम् अवङ् स्फोटायनस्य सूत्रात् अवङ् इति पदम् सूत्रस्य वृत्तिः गोरवं स्यादिन्द्रे गवेन्द्रः सूत्रार्थः एङ्गन्तस्य गो शब्दस्य अवङ् आदेशः भवति इन्द्रे परे अत्र उदाहरणमस्ति गो अधिकम् इन्द्र अतः गो इत्यत्र ओकारस्य स्थाने भविष्यति अत्र ग अवङ् इन्द्र अनेकालशीत् सर्वस्य इति परिभाषाया अस्य बाधं कृत्वा गिच् इति सूत्रेण अन्तिमस्य ओकारस्य स्थाने सः आदेशः अवङ् आदेशः भूत्वा आद्गुणः इति सूत्रेण सन्धिकार्यं क्रियते चेत् गवेन्द्रः इति रूपं निष्पाद्यते अत्र आदेशः वैकल्पिकं नास्ति तर्हि एकमेव रूपं निष्पाद्यते गवेन्द्रः इति अवङ् आदेशविधायकं सूत्रद्वयम् अस्माभिः पठितम् अवङ् स्फोटायनस्य तथा इन्द्रे च इन्द्रे परे अपि गो शब्दस्य अवङ् आदेशः भवति गो शब्दस्य अचिपरे सामान्येन अवङ् आदेशः भवति चतुर्थं सूत्रं दूराद्धुते च सूत्रे अस्मिन् पदत्रयं दूरात् पञ्चमी एकवचनान्तं पदं हुते सप्तमी एकवचनान्तं च इति अव्ययपदम् वाक्यस्य टेः प्लुत उदात्तः सूत्रस्य अनुवृत्तिः अत्र भवति अस्य अधिकारः अत्र आगच्छति वृत्तिः दूरात् संबोधने वाक्यस्य टेः प्लुतो वा सूत्रार्थः दूरात् संबोधने हुते वाक्यस्य टेः प्लुत भवति विकल्पेन सूत्रार्थः यदस्ति तत्र टेः प्लुतः पदद्वयं तर्हि टेः नाम किं टी संज्ञा अस्माभिः पूर्वं पठितं तर्हि पुनरेकवारम् अहं वदामि अचोन्त्यादि टी इति सूत्रेण टी संज्ञा क्रियते अचां मध्ये यः अन्त्यः अच् भवति सः आदिर्यस्य तस्य टी संज्ञा क्रियते तर्हि प्लुतसंज्ञा उकालो झस्व दीर्घप्लुतः इति सूत्रेण प्लुतसंज्ञा क्रियते त्रिमात्रस्तु प्लुतो ज्ञेयो इति उक्तिः अस्ति प्लुतसंज्ञा विषये अत्र उदाहरणमस्ति आगच्छ कृष्ण कृष्ण इत्यत्र यः अकारः टी संज्ञकः अकारः अस्ति तस्य प्लुत भवति प्लुतविधानं सूत्रेण क्रियते प्लुत त्रिमात्रस्तु प्लुतो ज्ञेयो इति उक्ति मया पूर्वमेव कथितं तर्हि प्लुत संज्ञकः यः भवति तस्य त्रिमात्रा भवति तर्हि उच्चारणं कथं करणीयम् आगच्छ कृष्ण इति मम अधुना पञ्चमं सूत्रमस्ति प्लुतप्रगृह्या अचि नित्यं प्लुतप्रगृह्या सूत्रे अस्मिन् पदत्रयं प्लुतप्रगृह्या सप्तमी बहुवचनान्तं पदम् अचि इति सप्तमी एकवचनान्तं पदं नित्यम् इति द्वितीया एकवचनान्तं पदं प्लुतप्रगृह्या अत्र समासः अस्ति प्लुतश्च प्रगृह्याः च अतः प्लुतप्रगृह्या पदं बहुवचनान्तं वर्तते अनेन सूत्रेण प्रकृतिभावः क्रियते प्रकृतिभाव नाम किं यथावत् एव तिष्ठति सन्धिकार्यं न भवति अतः प्रकृतिभाव इति उच्यते सूत्रस्य अर्थकरणाय प्रकृत्यान्तः पादम अस्य अनुवृत्तिः करणीया वर्तते वा प्रकृत्या इति पदम् अनुवर्तते सूत्रस्य वृत्तिः एते ची प्रकृत्या स्युः आगच्छ कृष्ण अत्र गौश्चरति सूत्रार्थः प्लुतप्रगृह्याः अचि परे नित्यं प्रकृतिभावः भवति अत्र नित्यम् इति शब्दः अस्ति तर्हि अत्र वैकल्पिकं नास्ति नित्यमेव प्रकृतिभावः भविष्यति प्रगृह्य सूत्र प्लुत नाम किम् इति तु मया चर्चितमेव तर्हि प्रगृह्य विषये तु अहम् अधिकं न वदामि इतः अग्रिमं सूत्रं यदस्ति इदुरे द्विवचनं प्रगृह्यं सूत्रे अस्मिन् प्रगृह्य संज्ञा प्रगृह्य नाम किम् इति कथितमेव तर्हि अहम् अस्य विषये अधिकं चर्चां न करोमि अत्र प्रकृतिभावः
भवति तर्हि किमपि सन्धिकार्यं न भविष्यति, यथावत् एव स्थास्यति। अस्य उदाहरणमस्ति आगच्छ कृष्ण अत्र गौश्चरति। अत्र प्लुतत्वम् अस्ति, तदनन्तरम् अत्र अस्य अच् वर्तते, अतः सन्धिकार्यं न भविष्यति, यथावत् एव तिष्ठति। धन्यवाद। दया भगिनी भूरिश्च धन्यवादाः। अधुना अस्माकं लघुसिद्धान्तकौमुदीवर्गस्य सहपाठिने सरोजभ्रात्रे निवेदयामि, सोऽपि पञ्चानां सूत्राणां वृत्त्यर्थौ उपस्थापयतु इति। सरोजभ्राता। आं भ्राता। सर्वेभ्यो नमो नमः। मम प्रथमसूत्रम् अस्ति इदुते द्विवचनं प्रगृह्यम्। अस्य सूत्रस्य अयम् अर्थः वृत्तौ लिखितः इदुदन्तं द्विवचनं प्रगृह्यसंज्ञं स्यात्। हरि एतौ विष्णु अमु गङ्गे अमुः। अस्य सूत्रस्य संस्कृते अर्थः भवति इदुदन्तम् अर्थात् इकारान्तम्, उदन्तम् अर्थात् उकारान्तम्, एदन्तम् अर्थात् एकारान्तम्। यत् द्विवचनं भवति तस्य प्रगृह्यसंज्ञा स्यात्। अस्य हिंदी अर्थ इकारांत द्विवचन, उकारांत द्विवचन और एकारांत द्विवचन प्रगृह्यसंज्ञक होता है। अस्य उदाहरण हरि एतौ। हरि एतौ इत्यत्र इको एणचिति सूत्रेण इकारस्य स्थाने यणादेशः प्राप्तः, किन्तु इदुते द्विवचनं प्रगृह्यम् इति सूत्रेण हरि इति इकारांत द्विवचनस्य प्रगृह्यसंज्ञा कृतायां प्लुत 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 प्रगृह्य अचनित्यम् इति सूत्रेण प्रकृतिभावकृते हरि एतौ इति रूपं सिद्धम्। मम द्वितीयसूत्रम् अस्ति अदोषो मात्। अस्य सूत्रस्य वृत्तौ यत् लिखितः अस्मात् पराविदुतौ प्रगृह्यौ स्तः। अमी ईसा रामकृष्णा वमु आशाते मात् किम् अमुके अत्र। अस्य संस्कृत अर्थ अस्मत् शब्द संबंधी यह मकारः तस्मात् परौ इदुतौ अर्थात इकार उकारौ प्रगृह्य संज्ञको भवतः। अत्र इतुत् इति पूर्वसूत्रात् अनुवर्तते, अर्थात इदुते द्विवचनं प्रगृह्यम् सूत्रात् इत उत् इति अनुवर्तते। अस्य हिंदी अर्थ भवति अदत् शब्द के मकार से परे इकार और उकार का प्रगृह्य संज्ञा होता है। उसका उदाहरण अमी ईसा। अमी इति अदत् शब्द पुल्लिंगे प्रथमा बहुवचनस्य रूपम् अस्ति। अत्र मकारात् परः यकारः, अतः अत्र प्रगृह्य संज्ञा स्यात्। अमी ईसा इत्यत्र अकः सवर्ण दीर्घ इति सूत्रेण सवर्ण दीर्घ प्राप्तः, तं प्रबाध्य अदोषमात् इति सूत्रेण प्रगृह्य संज्ञायाम् अमी ईसा इति रूपं सिद्धम्। मात् इति किम् अमुके अत्र। मात् इति ग्रहणं किमर्थम् अमुके अत्र। यदि मात् इति ग्रहणं न क्रियते तदा तु पूर्वसूत्रात् इकारस्यापि अनुवृत्तिः भवेत्। अमुके युक्त अत्र इत्यत्र ककारात् परस्य अदत् शब्द संबंधिनः इकारस्यापि प्रगृह्य संज्ञा स्यात्। तेन पूर्वरूपः न भवेत्। कृते तु मात् ग्रहणं ततः परस्य इकारस्य असंभावात् अनुवृत्तिः न भवति। मम तृतीयसूत्रं चादयो असत्त्वे। वृत्तौ यत् लिखितः अद्रव्यार्थाः आदयोः निपाताः स्युः। चादयः असत्त्वे इति पदच्छेदः सत्त्वं नाम द्रव्यम्। द्रव्यम् इति किम्? यत्र लिंगस्य संख्यायाः कारकस्य च प्रतीतिः भवेत् तद् द्रव्यम्। लिंगसंख्यान्वयित्वं द्रव्यत्वम्। असत्त्वं किम्? न अद्रव्यत्वम्। तस्मिन् असत्त्वे अर्थात् असत्त्वम् इति अद्रव्यत्वे विद्यमानः च द्रव्यम् अर्थः न भवति इति अद्रव्यार्थः। इसका हिंदी अर्थ द्रव्य अर्थ न होने पर च आदि निपात संज्ञक होता है।
चतुर्थसूत्रमस्ति प्रादयः। एते अपि तथा अद्रव्यार्थ प्रादयः अपि निपातसंज्ञाः भवन्ति। प्रादय भवति प्रपरा अपसम अनुव निस्निर्दुस्तुर्बियाङ्नि अधिपि सूत अभिप्रतिपरि सूप इति प्रादयः। द्विविंशति संख्यिका उपसर्गाः भवन्ति। उपसर्गा क्रियायोगे इति सूत्रात् उल्लिखिताः अस्ति, अतः तत्र द्रष्टव्याः। उसका हिंदी अर्थ द्रव्य अर्थ न होने पर प्र आदि भी निपात संज्ञक होता है। वह पंचम सूत्रम अस्ति निपात एकाजनांक। एकाचो निपात आंग वर्ज प्रगृहसात इंद्र उमेशः वाक्य स्मरणयोः रुंगित आंग एवं नु मन्यसे आ एवं कीलतत् अन्यत्र गीत आ ईसत् उष्माणम उष्णम। एकः चासु अच इति एकाच कर्मधारय समास न आंग अनांग आंग भिन्नः इत्यर्थः। आंग इति सूत्रस्य सामान्यर्थः संस्कृतेन आंग भिन्न एकाच निपातः प्रगृह्य संज्ञा भवति। आंग भिन्नः अर्थात आंग वर्जयित्वा इत्यर्थः। आंग इति निपातस्य प्रगृह्य संज्ञा न भवति इति फलितार्थः। इसका हिंदी अर्थ आंग को छोड़कर मात्र एक अच वाला निपात संज्ञा होता है। उसका उदाहरण ई इंद्रः। ई इंद्रः इत्यत्र अकः सवर्ण दीर्घ इति सूत्रेण सवर्ण दीर्घ प्राप्ते इकारस्य निपातस्य एकाचत्वात् आंग भिन्नत्वात् च निपात एकाजनांग इति सूत्रेण प्रगृह्य संज्ञायां कृतायां प्रगृह्यस्य अचि इति सूत्रेण प्रकृति भावे ई इंद्र इति रूपं सिद्धं। वाक्य स्मरणयोः गीत इति भाष्यवचनम् अस्ति। अर्थात अस्य अर्थ भवति वाक्य स्मरणे च गीत भिन्न भवति। वाक्य और स्मरण अर्थ में आ अंगित होता है, अन्यत्र गीत ही होता है। धन्यवाद। सरोज भ्रात्रे अनेकशः धन्यवादाः। अधुना अहं सुखमय महोदयाय निवेदयामि सोऽपि पञ्चसूत्राणि समुपस्थापयतु इति। सुखमय महोदय। नास्ति इति चिन्तयामि। महोदय सर्वेभ्यो नमो नमः। मम पञ्चसूत्राणि सन्ति। अहं बङ्गप्रदेशस्य, अतः प्रादेशिकभाषायाः प्रभावात् अन्तस्थो व वर्गीय वयोर्मध्ये उच्चारणदोषः अपेक्षते। त्रिषु सकारेषु अपि मूर्धन्य दन्तन्नकारेपि काचित् दोषः अपेक्षते। अतः आदौ क्षमां क्षमां याचे। मम प्रथमं सूत्रम् ओत्। वृत्तिः ओदन्तो निपातः प्रगृह्यः अहो ईशः। सरलार्थः ओकारान्त निपातस्य प्रगृह्य संज्ञा भवति। अहो ईशः इति उदाहरणे ओत् इति सूत्रेण अहो इत्यस्य प्रगृह्य संज्ञा भवति। यतः अहो इति शब्द ओकारान्तः अस्ति। यदा प्रगृह्य संज्ञा भवति तदा प्रकृतिभावः भवति, अर्थात् सन्धिकार्यं न भवति। अतः अत्र एचयवयवः इति सूत्रं न प्रयुज्यते। तर्हि अहो ईशः इति शब्दद्वयम् अविकृतरूपेण एव पूर्ववत् तिष्ठति। मम द्वितीयं सूत्रं संबुद्धौ साकल्यस्य तावनार्थे। संबुद्धि निमित्तकः ओकारो वा प्रगृह्यो अवैदिके इतो परे। विष्णुविति विष्णु इति। सरलार्थः एकवचनं संबुद्धिः इति सूत्रेण संबोधने प्रथमायाः एकवचनं संबुद्धिसंज्ञं
स्यात् संबुद्धि निमित्तकः ओकारस्य विकल्पे प्रगृह्यसंज्ञा भवति यदि परे अवैदिकः इति शब्द तिष्ठति तर्हि तत्र सन्धिकार्यं न भवति यथा विष्णु इति अत्र विष्णु शब्दस्य संबोधने प्रथमा विभक्तौ रूपं विष्णु अतः विष्णु इत्यस्य ओकारः संबुद्धि निमित्तकः अवैदिक प्रयोगे अनेन सूत्रानुसारेण एषः ओकारः संबुद्धिसंज्ञकः अतः प्रकृज्य अतः प्रकृतिभावः अतः सन्धिकार्यं न भूत्वा विष्णु इति एवं रूपं सिद्धते एचयोर्वयवः सूत्रेण विष्णु अधिकम् इति विष्णुवेति लोपशाकलस्य सूत्रेण बकारस्य लोपे विष्णु इति अतः विष्णु इति विष्णुवेति विष्णु इति रूपत्रयम् एव दृश्यते। मम तृतीयं सूत्रं मय ञो ओ वा वृत्तिः मयः परस्य ञो वो वा अचि किम् उक्तं किमु उक्तं सरलार्थः मय इत्यस्य परस्थित पुनः अच् प्रत्याहारान्तर्गतस्य कस्यापि वर्णस्य पूर्वस्थित यत् उङ् अस्ति तस्य विकल्पे व आदेशः भवति उङ् एकः निपातः अपि च उङ् एकाच् अर्थात् एकस्वरयुक्तः तस्मात् कारणात् निपात एकजनं सूत्रेण तस्य प्रकृतिसंज्ञा प्रकृतिभावश्च भवेत् परन्तु मयो ञो वो वा सूत्रेण विकल्पे तस्य निषेधः भवति पुनः ओकारस्य वकारादेशः भवति तर्हि किमु उक्तं पश्यां परिस्थितौ निपात एकजनं सूत्रेण किमु उक्तम् इति रूपम् एव तिष्ठति परन्तु अनेन सूत्रेण किम् उक्तम् इति रूपम् आयाति अतः किमु उक्तं किम् उक्तम् इति रूपद्वयम् एव सिद्धम्। मम चतुर्थ सूत्रम् इको सवर्णे साकल्यस्य ह्रस्वस्य वृत्तिः पदन्त इको ह्रस्वाशु रसवर्णे च ह्रस्वविधि समर्थत न शरसन्धि चक्री अत्र चक्रत्र पदन्त इति किम् गौर्यो सरलार्थ अशवर्ण अच यदि परे अस्ति तर्हि पदान्त इक् विकल्पे ह्रस्वः भवति चक्री अत्र ऐषां परिस्थितौ इको यनचि सूत्रेण सन्धिकार्यं भूत्वा चक्रेत्र इति रूपं सिद्धते परन्तु अनेन सूत्रेण चक्री इति शब्दस्य अन्त्य दीर्घ इकारः ईकारः विकल्पे ह्रस्व इकारः भवति तर्हि चक्री अत्र ह्रस्व विधान कारणात् पुनः सन्धिकार्यं न भवति अतः चक्री अत्र इति रूपम् आयाति अतः एकः प्रश्नः आगच्छेत् चक्री अधिकम् अत्र चक्रत्र किमर्थं न भवेत् यदि चक्री अधिकम् अत्र चक्रत्र एवं कुर्मः तर्हि ह्रस्व विधानं व्यर्थं भवति अतः ह्रस्व विधानात् अनन्तरं सन्धिकार्यं न करणीयम् पदन्ते किं केवलं पदन्तस्य इकः एव ह्रस्वादेशः भवति गौरी ओ अत्र गौरी न पदं परन्तु प्रातिपदिकम् अतः गौरी इति शब्दस्य दीर्घ ईकारस्य ह्रस्वादेशः न भवेत् अतः इको यनचि सूत्रेण यनादेशे गौर्यो इति रूपं सिद्धते। मम पंचमं तथा अन्तिमं सूत्रम् अचोरुहाभ्यां द्वे वृत्तिः अचः पराभ्यां रेफ हकाराभ्यां परस्य
यरो देवास्त गरियो न समासी वाक्यशः सरलार्थ यदि अच परे रेप वर्तते अथवा हकारः वर्तते पुनः तदनन्तरं यर् वर्तते तर्हि यर् वर्णस्य विकल्पे दित्तः भवति यथा गौरी अधिकम ओ गौरीयोः यकारस्य दित्तः अतः इको जनची सूत्रेण गौरी अधिकम ओ अत्र इको जनची सूत्रेण गौरी अधिकम ओ गौरीयो परंतु अनेन सूत्रेण यकारस्य दित्त भूत्वा गौरी अधिकम ओ गौरीयोः इति रूपम् आयाति अतः गौरीयो गौरीयो एवं रूपद्वयम् एव सिद्धते न समासे इत्युक्ते समासे एवं न भवति अतः पापी अश्यः इति परिस्थितो वाक्यशः एव भवति न तु वाक्यशः अर्थात पकारस्य दित्वः न भवेत्। सर्वेभ्यो नमो नमः धन्यवादः। सुखमय महोदयाय बहुधा धन्यवादाः। अधुना अहं निवेदयामि लक्ष्मण महोदयाय निवेदयामि सोऽपि पञ्चानां सूत्राणां वृत्त्यर्थौ उपस्थापयतु इति। लक्ष्मण महोदय। आम् आम् अनुजे दृश्यते वा? आमां दृश्यते श्रूयते च। नमः सर्वेभ्यः। मम प्रथमसूत्रमस्ति ऋत्यकः। षष्ठे अध्याये प्रथमपादे 28+100 सूत्रम्। वृत्तिः ऋतिपरे पदान्त अकः प्राग्वत् वा। व्याख्या एतत् विधिसूत्रमस्ति। अस्य सूत्रस्य पदच्छेदः ऋति अकः इति। ऋतिपदं सप्तम्यन्तम् एकवचनाञ्च अकः इति पदं षष्ट्यन्तम् एकवचनाञ्च किन्तु पदद्वयेन सूत्रार्थः न लभ्यते। सूत्रार्थस्पष्टीकरणाय इको सवर्णे साकल्यस्य ह्रस्वश्च इति सूत्रात् साकल्यस्य ह्रस्वः च इति पदयोः प्रकृत्यान्तः पादम् अव्ययपरे इति सूत्रात् प्रकृत्या इति पदस्य येङ्गः पदान्तात् इति सूत्रात् च पदान्तात् इत्यस्य अनुवृत्तिः भवति। अपदान्तात् इति पदम् अकः इत्यस्य विशेषणमस्ति। अतः षष्ट्यन्ते विपरिणतं भवति। अकः इति प्रत्याहारः अस्ति। एतत् अन्तर्गतः आ इ उ ऋ ल च इति पञ्चस्वराः समाहिताः सन्ति। सूत्रस्य भावार्थः इत्थं वर्तते। ह्रस्वे ऋकारे परे सति पदान्तानां दीर्घानां ह्रस्वानां वा आ इ उ ऋ ल च इति वर्णानां स्थाने विकल्पेन क्रमशः ह्रस्वः अकारः इकारः उकारः ऋकारः लिकारः च इति वर्णाः आदिष्टाः भवन्ति। ह्रस्वादेशः प्रकृतिवत् भवति। अर्थात् ह्रस्वादेशे सति सन्धिकार्यं न भवति। अत्र ह्रस्वानाम् आ इ इत्यादीनां वर्णानां स्थाने ह्रस्वादेशस्य अभिप्रायमेव वर्तते। यतेषु स्थलेषु
विकल्पेषु सन्धिकार्यं न भवति। उदाहरणं ब्रह्मा ऋषिः इत्यत्र ह्रस्वे ऋकारे परे सति पदान्तस्य अक् प्रत्याहार अन्तर्गतस्य आकारस्य स्थाने ह्रस्वः अकारः आदिष्टो भूत्वा ब्रह्म अ ऋषिः ब्रह्म ऋषिः इति रूपं निष्पद्यते। अत्र प्रकृतसूत्रेण प्रकृतिभावात् आद्गुणः इति सूत्रेण प्राप्तः गुणादेशः न भवति, किन्तु अयं ह्रस्वादेशः विकल्पेन भवति। अतः तद् अभावपक्षे ब्रह्मा ऋषिः इत्यत्र आद्गुणः इति सूत्रेण गुणादेशे अर् भवति। ब्रह्म अर् ऋषिः ब्रह्मर्षिः इति रूपं निष्पद्यते। अत्र एतत् स्मरणीयं विद्यते यत् पदान्तस्य अक् इत्यस्य स्थाने ह्रस्वादेशः भवति, न तु अपदान्तस्य अक् इत्यस्य स्थाने। उदाहरणार्थम् आ ऋच्छत् इत्यत्र आ इति अक् तु विद्यते, किन्तु पदान्तः नास्ति। अतः ह्रस्वे ऋकारे परे सति अपि तत्स्थाने श्रूयते वा? आं महोदय, श्रूयते। ह्रस्वादेशः न भवति। तदनन्तरं ह्रस्वादेश अभावपक्षे आटश्च इति सूत्रेण आर् इति वृद्धि एकादेशः भवति, तदा आर्च्छत् इति रूपं निष्पद्यते। मम अग्रिमसूत्रमस्ति स्थोः स्थुना स्चुः। अष्टमे अध्याये चतुर्थपादे चत्वारिंशत्तमं सूत्रम्। वृत्तिः सकार थकार वर्गयोः शकार चकार वर्गाभ्यां योगे शकार चकार वर्गौ स्तः। व्याख्या एतदपि विधिसूत्रमस्ति। अस्मिन् सूत्रे पदत्रयं वर्तते। स्थोः षष्ट्यन्तं पदं, स्थुना तृतीयान्तं पदं, स्चुः प्रथमान्तं पदं। शकारेण चवर्गेण इत्युक्ते शकारः चकारः चकारः जकारः जकारः ञकारः इत्येतैः वर्णैः च योगे शकारस्य तवर्गस्य इत्युक्ते सकारस्य ता थ द ध न इत्येषां वर्णानां च स्थाने क्रमशः शकारः चवर्गीयाः वर्णाः च भवन्ति इति अस्य सूत्रस्य अर्थः। अत्र एतद् अवधेयम् अस्ति यत् स्थानिनः आदेशस्य च समानसंज्ञकत्वात् यथा संज्ञम् अनुदेशः समानम् इत्यनया परिभाषया आदेशाः क्रमेण प्रथमस्य स्थाने प्रथमः, द्वितीयस्थाने द्वितीयः इत्येवं क्रमेण भवन्ति। एवञ्च सकारस्य स्थाने शकारः, तकारस्य स्थाने चकारः, तकारस्य स्थाने चकारः, दकारस्य स्थाने जकारः, धकारस्य स्थाने जकारः, नकारस्य स्थाने ञकारः इत्येवं क्रमेण भवन्ति। एतेषाम् उदाहरणानि यथा रामश्शेथे, रामश्चिनोति, सच्चित्, शार्ङ्गिन् जयः। अग्रिमसूत्रमस्ति शात्। अष्टमे अध्याये चतुर्थपादे 43तमसूत्रमस्ति। वृत्तिः सात् परस्य तवर्गस्य
छुत्वं न स्यात्। एतदपि एतद् निषेधसूत्रमस्ति। अस्मिन् सूत्रे एकमेव पदं वर्तते, शात् इति। तोः षि इति सूत्रात् तोः इति अनुवर्तते। एवं शकारात् उत्तरस्य तवर्गस्य स्थाने चवर्गः आदेशः न भवति इति अस्य सूत्रस्य अर्थः। यथा विष्णः विश् अधिकं नः इत्यत्र स्तोः स्थुना स्तुः इत्यनेन शकारेण योगे तवर्गस्य स्थाने चवर्गः आदेशः प्राप्तः। तस्य प्रकृतसूत्रेण शात् इत्यनेन शकारात् उत्तरस्य तवर्गस्य नकारस्य स्थाने चवर्गादेशः निषेधो भूत्वा विष्णः इति सिद्ध्यति। एवमेव प्रश्नः। अन्यसूत्रमस्ति स्थुना ष्ठुः। अष्टमाध्याये चतुर्थपादे 40तम सूत्रमेतत्। स्थुना तृतीयान्तं पदं, ष्ठुः प्रथमान्तं पदं। वृत्तिः स्तोः ष्ठुना योगे टुः स्यात्। व्याख्या एतत् अपि विधिसूत्रमस्ति। अस्मिन् सूत्रे पदद्वयं वर्तते, स्थुना ष्ठुः इति। स्तोः स्थुना ष्ठुः इति सूत्रात् स्तोः इति अनुवर्तते। शकारेण तवर्गेण च योगे सकारस्य तवर्गस्य च स्थाने शकारः तवर्गस्य आदेशः भवन्ति इति सूत्रस्य अर्थः। यथा संज्ञम् अनुदेशः समानम् इति परिभाषया एते आदेशः यथाक्रमं भवन्ति। उदाहरणं रामः रामष्टीकते, फेष्टा, थट्टीका, चक्रिं डौकसे। अन्यसूत्रमस्ति न पदान्तात् ठोः अनाम्। वृत्तिः पदान्तात् टवर्गात् परस्य नामः ष्ठुः न स्यात्। व्याख्या एतत् निषेधसूत्रमस्ति। अस्मिन् सूत्रे पदचतुष्टयं वर्तते। न अव्ययं, पदान्तात् पञ्चम्यन्तं पदं, ठोः पञ्चम्यन्तं पदं, अनां लुप्त षष्ट्यन्तं पदम्। अत्र स्तोः इति पदं स्तोः स्थुना ष्ठुः इति सूत्रात्, तदा ष्ठुः इति पदं स्थुना ष्ठुः इति सूत्रात् अनुवर्तते। एवं सूत्रस्य अर्थः भवति अपदान्तात् टवर्गात् उत्तरस्य नाम इत्यस्मात् भिन्नस्य शकारस्य तवर्गस्य वा स्थाने षुट्वं न भवति। यथा षट् सन्तः, षट् अधिकं सन्तः इत्यत्र षट् इत्यस्य सुप्तिङन्तं पदम् इत्यनेन सुबन्धत्वात् पदसंज्ञायां सत्यां ष्ठुना ष्ठुः इत्यनेन टवर्गीयवर्गेण टकारेण योगे सकारस्य स्थाने प्राप्तस्य ष्ठुत्वस्य प्रकृतसूत्रेण न पदान्तात् ठोरणाम् इत्यनेन पदान्तात् टकारात् परस्य सकारस्य स्थाने शकार आदेशः निषेधे सति षट् सन्तः इत्यनेन प्रयोगः जायते। एवमेव षट् सेते। पदान्तात् किम्? इयम् अत्र शङ्का उत्पद्यते यत् सूत्रे पदान्तात् इस्य पदस्य किं प्रयोजनम्? अस्य शङ्कायाः समाधानम् उच्यते ईङ् धातोः लट् लकारस्य प्रथमपुरुषस्य एकवचने आत्मनेपदे ईङ् अधिकं थे इति स्थितौ ष्ठुना ष्ठुः इत्यनेन ठवर्गीय वर्णेन ठकारेण
योगे तकारस्य स्थाने टकारः आदेशः प्राप्तः यदि प्रकृतसूत्रे पदान्तात् इति पदं नास्ति न ठोराणाम् इत्येतावन्मात्रं सूत्रमस्ति। तेन च अपदान्ते अपि तवर्गात् परस्य तवर्गस्य नाभिन्नस्य ष्टुत्व प्रतिषेधः प्रकृत प्रसंगो अपि उच्यते। तथा च ईङ्गते इत्यत्र अपि ष्टुत्वस्य प्रतिषेधः स्यात् स च अनिष्टः भवति। दृश्याः अनिष्टापत्तेः वारणाय उक्तम् अपदान्तात् इति। तेन पदसंज्ञायाः अभावे ईड् अधिकं थे इत्यत्र षुत्वं भूत्वा ईठ्ठते इति रूपं सिद्ध्यति। ठोः किं द्वितीय शंका वर्तते। प्रकृतसूत्रे ठोः इत्यस्य पदस्य किं प्रयोजनम्? अस्याः शंकायाः समाधाने प्रकृतसूत्रे ठोः इत्यस्य पदस्य अभावे पदान्तात् शकारात् उत्तरस्य अपि शकारस्य तवर्गीयवर्णानां च स्थाने ष्टुत्वस्य प्रतिषेधः प्रयुज्यते। यथा सर्पिष् अधिकं थमम् इत्यत्र थमप् प्रत्यये परतः स्वादिष् सर्वनामस्थाने स्वादिष् असर्वनामस्थाने इत्यनेन सूत्रेण सर्पिष् इत्यस्य पदसंज्ञायां सत्यां ठोः इत्यस्य अभावे पदान्तात् शकारात् परस्य थमप् प्रत्ययस्य तकारस्य ठुत्वं न स्यात् स च अनिष्टः एव। ठोः इति ग्रहणेन तु पदान्तात् टवर्गात् उत्तरस्य एव ष्टुत्वस्य प्रतिषेधः भवति न तु शकारात् उत्तरस्य। एवं ष्टुत्वे सति सर्पिष्ठमम् इति प्रयोगः जायते। अत्र एकं वार्तिकमस्ति। अनां नवति नगरीणाम् इति। अनां नवति नगरीणां षष्ट्यन्तं पदाः अ इति अव्ययम्। एतत् वार्तिकमस्ति। वार्तिकस्य अर्थः एतत् वार्तिकमस्ति। अत्र पदत्रयं वर्तते। अनां नवति नगरीणाम् इति तदा वाच्यं। पदान्तात् टवर्गात् उत्तरस्य अनां नवति नगरीणां नकार वर्जितस्य स्थोः शकारस्य तवर्गस्य च ष्टुत्वं शकारः टवर्गश्च न स्यात् इति वक्तव्यम्। यथा क्षन्नां षड् अधिकं नाम इत्यत्र न पदान्तात् ठोरणाम् इत्यनेन नाम वर्जितस्य तवर्गस्य स्थाने ष्टुत्वस्य निषेधः विहितः। अतः अत्र नाम इत्यत्र नकारस्य ष्टुः इत्यनेन सूत्रेण तवर्गः नकारः आदेशः भूत्वा षड् अधिकं नाम इति स्थितौ प्रत्यये भाषायां नित्यम् इत्यनेन डकारस्य नकारादेशः क्षन्नाम् इति प्रयोगः जायते। एवमेव क्षन्नवति षण्नगर्यः। धन्यवादः। दोषः सन्धि चेत् क्षम्यताम्। महोदयाय बहुशः धन्यवादाः। अधुना सर्वेपि सम्यक्तया समुपस्थापितवन्तः पञ्चसूत्राणि। अतः सर्वेभ्यः पुनरेकवारं बहुशः धन्यवादाः। अधुना अहम् अग्रिमनिर्देशाय परमेशगुरवे निवेदयामि। कृपया निर्देशान् यच्छन्तु इति। नमस्कारः।
हरि ओम्। आं नमो नमः। भवतां समेषामपि उपस्थापनं बहु उत्तमम् आसीत्। एवमेव अस्माभिः इदानीम् एतेषु दिनेषु समाचरिष्यते। अद्यतनं ह्यस्तनं भवद्भिः यद् उपस्थापनं कृतम् आसीत् तद् यूट्यूब् मध्ये मया स्थापितमस्ति। तत्र गत्वापि भवन्तः द्रष्टुं शक्नुवन्ति। अद्यतनम् इदानीं अर्धहोरानन्तरं लैव् चलिष्यति 10 संस्कृतप्रदेशु मध्ये ह्यस्तनं, तो तदपि भवन्तः द्रष्टुं शक्ष्यन्ति। अन्यः कश्चन प्रश्नः अस्ति चेत् अवश्यं भवन्तः पृच्छन्तु। पुनश्च कथं वयम् एतद् इतोपि रुचिकरं कर्तुं शक्नुमः तदर्थमपि भवन्तः चिन्तयन्तु। सुमा भगिनीं निवेदयामि, श्वः निमित्तम् अग्रे येषां छात्राणाम् उपस्थापनं भवितुमर्हति तेषामपि कृपया सूचीं करोतु इति। अन्यत् भवतां कश्चन प्रश्नः अस्ति चेत् अवश्यं पृच्छन्तु भवन्तः। नमस्कारः।